इदानीं रामेश्वरस्य शिवमन्दिरस्थाने अस्मि अहं, यत्र भगवान् रामः रामायणकथायां लक्ष्मणेन सह तस्य पितुः देहवियोगस्य अनन्तरम् अत्र आगत्य तस्य पितुः कृते क्रियां कृतवान्, अत्र शिवमन्दिरस्य लिङ्गस्थापनं कृतवान्, तदनन्तरं शिवपूजां कृत्वा तस्य पितुः मोक्षाय प्रार्थनां कृतवान्। बृहत् मन्दिरमेव, बृहत् प्राङ्गणमेव, किन्तु तत्र ते दूरवाणी उपयोगं न अनुवादं दूरवाणी उपयोगाः उपयोगस्य कृते अनुवादं न ददाति, ते न ददति। बहु सम्यक् मन्दिरमेव, बृहत् मन्दिरमेव, रामनाड् जनपदे अस्ति मन्दिरं, रामेश्वरं मन्दिरं। मन्दिरस्य अन्ते तीर्थकूपः, तीर्थकूपाः सन्ति, द्वादशतीर्थकूपाः सन्ति। तत्र जनाः द्रोणी उपयुज्य तीर्थजलं तेषां शिरस्य उपरि स्थापयन्ति। तदनन्तरं पितृकर्मपूजाः सर्वम् अत्र जनाः कुर्वन्ति, मोक्षाय एव, आत्ममोक्षाय एव। किञ्चित् सम्मर्दः अधिकमेव अत्र, इत्युक्ते मन्दिरस्य अन्तः सम्मर्दः न्यूनमेव, किन्तु बहिः रामेश्वरं नगरपरिसरे तु बृहत् सम्मर्दः एव, वाहनसम्मर्दः, जनानां सम्मर्दः, भक्तजनानां सम्मर्दः, मध्ये मध्ये मृगाः अपि आगच्छन्ति, गावः अपि आगच्छन्ति। इदु बहु पुरातनप्रसिद्ध हैन्दवजनानां पुण्यस्थानमेव।